स्वागतम्। सप्तमपाठस्य तृतीयं भागम् अधुना पठामः। गते भागे वयं लङ्लकारस्य क्रियापदस्य निर्माणं पठितवन्तः। अधुना लङ्लकारस्य क्रियापदानां निर्माणे अस्माभिः इतोपि ज्ञातव्यम् अस्ति। पश्यन्तु। प्र, परा, अप, सम, अनु, अव, निस्, निर्, दुस्, दुर्, वि, आङ्, नि, अधि, अपि, अति, सु, उत्, अभि, प्रति, परि, उप इति 22 उपसर्गाः सन्ति। अहं कानिचन क्रियापदानि वदामि। ध्यानेन पश्यन्तु, शृण्वन्तु च। उपविशति, उत्पतति, प्रणमति। भवन्तः पश्यन्ति यत् प्रत्येकं क्रियापदस्य आरम्भे कश्चन उपसर्गः योजितः अस्ति। विशति इति क्रियापदस्य आरम्भे उप इति उपसर्गः योजितः अस्ति। उपसर्गेण सहितं उपविशति इति रूपं निर्मितम् अस्ति। विशति एतस्य अर्थः प्रवेशं करोति इति भवति। परन्तु यदा उप इति उपसर्गं योजयामः तदा उपवेशनं करोति इति अर्थः भवति। अर्थात् बैठता है। एवमेव उत्पतति इत्यत्र पतति इति क्रियापदस्य आरम्भे उत् इति उपसर्गः योजितः अस्ति। मात्रं पतति इति एतस्य पदस्य अर्थः पतनं भवति इति भवति। परन्तु यदा उत् इति उपसर्गम् आरम्भे योजयामः तदा उत्पतति इति। एतस्य अर्थः भवति डयनं करोति इति। अर्थात् उड़ता है। एवमेव प्रणमति इत्यत्रापि नमति इति क्रियापदस्य आरम्भे प्र इति उपसर्गः योजितः अस्ति। ततः प्रणमति इति क्रियापदं भवति, यस्य अर्थः भवति प्रणामं करोति इति। अधुना लङ्लकारे कथम् उपसर्गः योजनीयः इति पश्यामः। पूर्वम् उक्तम् उदाहरणत्रयं लङ्लकारे कथं भवति इति पश्यामः। तत्र प्रथमम् उपाविशत् इति। उपाविशत् इति रूपं लङ्लकारे भवति। एतस्य एव लट्लकारे उपविशति इति क्रियापदं भवति इति वयं जानीमः। अत्र उपसर्गं विना किं रूपं भवति? आम्, विशति इति रूपं भवति। विशति एतस्य लङ्लकारस्य क्रियापदं किं भवति? उत्तमम्, अविशत् इति भवति। एतत् लङ्लकारस्य रूपं निर्मातुम् अस्माभिः किं किं कृतम्? सम्यक्, विशति इति एतस्य आरम्भे अवर्णः योजितः। अन्ते विद्यमानस्य ईवर्णस्य लोपः अपि कृतः। साधु, तर्हि एवमेव उपविशति इति एतस्य अपि लङ्लकारस्य क्रियापदं निर्मान्तु। पश्यन्तु। लङ्लकारे सर्वदा उपसर्गयोगात् पूर्वमेव अयोजनीयः भवति। अर्थात् क्रियापदेन सह आदौ अवर्णः योजनीयः, तदनन्तरम् उपसर्गः योजनीयः, अनन्तरं सन्धिकार्यं कर्तव्यं भवति। पश्यन्तु, उपविशति इति क्रियापदम् अस्ति। वयं जानीमः यत् अत्र उप इति उपसर्गः योजितः अस्ति। लङ्लकारे तु वयम् आदौ उपसर्गं न योजयामः, आदौ
अवर्णम् एव योजयामः। अविशति इति भवति। अधुना उप इति उपसर्गं योजयामः। उप अविशति इति भवति। अधुना पश्यन्तु, अत्र किमपि सन्धिकार्यं भवितुम् अर्हति वा? आम्, सत्यम्। उप अविशति अत्र दीर्घसन्धिः भवति। मेलनेन उपाविशति इति भवति। अधुना ईवर्णस्य लोपं कुर्मः। उपाविशत् इति रूपं भवति। एतत् उपाविशत् इति रूपमेव लङ्लकारस्य शुद्धं क्रियापदं भवति। अधुना उत्पतति इति लट्लकारस्य लङ्लकारे किं रूपं भवति इति पश्यामः। लङ्लकारस्य निर्माणार्थं क्रियापदस्य आरम्भे अवर्णं योजयामः। अन्तिमस्य ईवर्णस्य च लोपं कुर्मः इति वयं जानीमः। पतति इति क्रियापदस्य आरम्भे अवर्णं योजयामः। अपतति इति भवति। इदानीम् उत् इति उपसर्गम् आरम्भे योजयामः। उत् अपतति इति भवति। किञ्चित् सन्धिप्रकरणं स्मरन्तु। उत् अपतति इत्यत्र किमपि सन्धिकार्यं भवितुमर्हति वा? आम्, सत्यम्। उत् इति उपसर्गस्य तवर्णस्य स्थाने दवर्णः भवति इति वयं व्यञ्जनसन्धिप्रकरणे पठितवन्तः। उद् अपतति इति भवति। मेलनेन उदपतति इति भवति। अधुना अन्तिमस्य ईवर्णस्य अपि लोपं कुर्मः। उदपतत् इति लङ्लकारस्य रूपं भवति। अधुना प्रणमति इति लट्लकारस्य रूपम् अस्ति। एतस्य रूपस्य लङ्लकारे परिवर्तनं कुर्वन्तु। प्रणमति इत्यत्र प्र उपसर्गः भवति। नमति इति क्रियापदं भवति। लङ्लकारार्थम् आदौ क्रियापदस्य आरम्भे अवर्णं योजयामः। अनमति इति भवति। अधुना प्र इति उपसर्गम् अपि योजयामः। प्र अनमति इति भवति। अत्र दीर्घसन्धिं कुर्मः। प्रानमति इति भवति। अन्तिमस्य ईवर्णस्य लोपं कुर्मः। प्रानमत् इति भवति। प्रानमत् इति पदे प वर्णात् परे ऋ वर्णः अस्ति। पदस्य मध्ये न वर्णः अपि अस्ति। अतः न वर्णस्य स्थाने कः वर्णः आगच्छेत्? आम्, समीचीनम्। ऋवर्णात् परे यदि न वर्णः भवति तर्हि न स्थाने ण वर्णः भवति इति व्यञ्जनसन्धिप्रकरणे वयं पठितवन्तः। अतः लङ्लकारे प्राणमत् इति रूपं भवति। अधुना रिक्तस्थानानि पूरयन्तु। धातोः उपसर्गस्य च निर्देशः कोष्ठके कृतः अस्ति। भवन्तः धातोः उपसर्गस्य च मेलनं कृत्वा लङ्लकारस्य क्रियापदं रिक्तस्थाने पूरयन्तु। तत्र प्रथमं वाक्यम् अस्ति खगाः जालमादाय आकाशे। अस्माकं सविधे उत् इति उपसर्गः अस्ति। पत् इति च धातुः अस्ति। वाक्ये खगाः इति कर्तृपदं बहुवचने अस्ति। अतः रिक्तस्थाने बहुवचनस्य एव रूपं भवेत्। पश्यन्तु, पत् धातोः लङ्लकारस्य प्रथमपुरुष बहुवचने पतन्ति इति रूपं भवति। अत्रापि आरम्भे उत् उपसर्गम् आ वर्णं च योजयित्वा अन्तिमस्य इकारस्य लोपं कुर्मः। एवं सन्धिकार्यं कृत्वा उदपतन्त् इति बहुवचनस्य रूपं निर्मामः। उदपतन्त् इत्येव किल रिक्तस्थाने पूरयामः?
नैव नैव। अत्र इतोपि एकः नूतनः नियमः योजनीयः अस्ति। बहुवचने अन्तिमस्य इकारस्य लोपेन सहैव तस्मात् पूर्वं यः त वर्णः भवति तस्य अपि लोपं कुर्मः। अतः उदपतन्त् इत्यस्य त वर्णस्य लोपेन उदपतन् इति रूपं भवति। अधुना उदपतन् इति लङ्लकारे बहुवचनस्य रूपं रिक्तस्थाने लिखामः। खगाः जालमादाय आकाशे उदपतन् इति वाक्यं भवति। उदपतन् अर्थात् डयनं कृतवन्तः। अधुना द्वितीयं वाक्यं पश्यामः। एकदा एकः कृष्णः सर्पः कोटरे। अस्माकं सविधे प्र इति उपसर्गः अस्ति। विश् इति च धातुः अस्ति। वाक्ये सर्पः इति कर्तृपदस्य अनुगुणम् एव रिक्तस्थाने लङ्लकारस्य प्रथमपुरुषस्य एकवचनस्य एव रूपं पूरणीयम्। विश् धातोः लङ्लकारे प्रथमपुरुषस्य एकवचने किं रूपं भवेत्? आम्, सम्यक्, अविशत् इति रूपं भवति। अविशत् इति पदस्य अग्रे प्र इति उपसर्गः अपि योजनीयम् अस्ति। प्राविशत् इति रूपं भवति। एतत् पदं रिक्तस्थाने पूरयामः। एकदा एकः कृष्णः सर्पः कोटरे प्राविशत् इति सम्पूर्णं वाक्यं भवति। प्राविशत् अर्थात् प्रविष्टवान् अथवा प्रवेशं कृतवान्। तृतीयं वाक्यम् अस्ति सः नाहं गर्वं करोमि इति। अत्र कर्तृपदं सः इति सर्वनामशब्दः एकवचने अस्ति। अतः रिक्तस्थाने अपि लङ्लकारे प्रथमपुरुष एकवचनस्य रूपं स्थापनीयम्। वद् धातोः लङ्लकारस्य प्रथमपुरुष एकवचनस्य रूपं किम्? आम्, समीचीनम्, अवदत् इति भवति। अधुना प्रति इति उपसर्गम् अपि योजयामः। प्रति अवदत् इति भवति। अत्र किं सन्धिकार्यं भवति? अत्र यण्सन्धिः भवति। अर्थात् प्रति इत्यस्य ईवर्णस्य स्थाने यवर्णः भवति। प्रत् य अवदत् इति भवति। एतेषां मेलनेन प्रत्यवदत् इति भवति। प्रत्यवदत् इति रिक्तस्थाने पूरयामः। सः प्रत्यवदत् नाहं गर्वं करोमि इति वाक्यं भवति। प्रत्यवदत् इत्युक्ते प्रतिवचनम् उक्तवान्। चतुर्थं वाक्यम् अस्ति छात्रः पुरस्कारम्। अत्रापि रिक्तस्थाने लङ्लकारे प्रथमपुरुष एकवचनस्य रूपं पूरणीयम् अस्ति। आप् इति धातोः लङ्लकारे प्रथमपुरुषे एकवचने आप्नोत् इति रूपं भवति। प्र इति उपसर्गम् अपि योजयामः। प्र आप्नोत् इति भवति। अधुना प्र आप्नोत् अत्र दीर्घसन्धिं कुर्मः। प्राप्नोत् इति भवति। एतत् पदं रिक्तस्थाने स्थापनेन छात्रः पुरस्कारं प्राप्नोत् इति वाक्यं भवति। पञ्चमं वाक्यम् अस्ति बुद्धः सर्वं परहिताय। बुद्धः
इति कर्तृपदस्य अनुसारं रिक्तस्थाने लङ्लकारस्य प्रथमपुरुष एकवचनस्य रूपं पूरणीयम्। सृज् धातोः लङ्लकारस्य प्रथमपुरुष एकवचनस्य रूपम् असृजत् इति भवति। ततः पूर्वम् उत् इति उपसर्गं योजयामः। उत् असृजत् इति भवति। सन्धिकार्ये त वर्णस्य स्थाने द वर्णम् आनयामः। मेलनेन उदसृजत् इति रूपं भवति। बुद्धः सर्वं परहिताय उदसृजत् इति वाक्यं भवति। उदसृजत् अर्थात् त्यक्तवान् अथवा समर्पितवान्। अन्तिमं षष्ठं वाक्यं पश्यन्तु। सः सर्वत्र धर्मप्रचाराय। अत्रापि लङ्लकारस्य प्रथमपुरुष एकवचनस्य रूपं पूरणीयम्। आहरत् इति हृधातोः लङ्लकारस्य प्रथमपुरुष एकवचनस्य रूपं भवति। अधुना वि उपसर्गस्य अपि योगं कुर्मः। वि आहरत् इत्यत्र यण्सन्धिः भवति। ई स्थाने य इति वर्णः भवति। व य आहरत् इति भवति। व्यहरत् इति लङ्लकारस्य प्रथमपुरुष एकवचनस्य रूपं भवति। एतत् रिक्तस्थाने स्थापनेन सः सर्वत्र धर्मप्रचाराय व्यहरत् इति वाक्यं भवति। मित्राणि, एवं प्रकारेण सप्तमस्य अभ्यासस्य तृतीयः भागः अत्र समाप्तः भवति। अग्रिमे भागे इतोपि लङ्लकारस्य क्रियापदानाम् अभ्यासं करिष्यामः। पुनः मिलामः। धन्यवादः।